कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमाह्निकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु। मातः समस्त जगताम् मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रित जनप्रिय दानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्द लोचने भवतु प्रसन्न मुख चन्द्रमण्डले विधिशङ्करेन्द्र वनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे। अद्र्यादि सप्त ऋषयः समुपास्य सन्ध्याम् आकाश सिन्धु कमलानि मनोहराणि आदाय पादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पञ्चाननाब्ज भव षण्मुख वासवाद्याः त्रैविक्रमादिचरितम् विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। ईषत् प्रफुल्ल सरसीरुह नारिकेल पूगद्रुमादिषु मनोहर पारिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तम पञ्जरस्ताः पात्रावशिष्ट कदली फलपायसानि भुक्त्वा सलीलमथ केळि सुखाः पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम्। तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायन्तनन्त चरितम् तव नारदोऽपि भाषा समग्रमसकृत्कर चारुरम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्द रसानुविद्ध झङ्कार गीत निनदैः सह सेवनाय निर्यात्युपान्त सरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषा गणेन वरदध्नि विमध्यमाने घोषालयेषु दधिमन्थन तीव्र घोषाः रोषात् कलिम् विदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेश मित्र शतपत्र गताळिवर्गाः हर्तुम् श्रियम् कुवलयस्य निदाङ्गलक्ष्म्या भेरी निनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिल लोकबन्धो श्री श्रीनिवास जगदेक दयैक सिन्धो श्रीदेवता गृह भुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिल लोकबन्धो श्री श्रीनिवास जगदेक दयैक सिन्धो श्रीदेवता गृह भुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लव निर्मलाङ्गाः श्रेयोर्दिनो हर विरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरवेत्र हतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैल गरुडाचल वेङ्कटाद्रि नारायणाद्रि वृषभाद्रि वृषाद्रि मुख्याम् आख्याम् त्वदीय वसतेरनिशम् वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवा परा शिव सुरेश कृशानुधर्म रक्षोऽम्बुनाथ पवमान धनाधिनाथाः बद्धाञ्जलि प्रविलसन्निज शीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। घाटीषु ते विहग। लीलाधिकार महिमाधिकमर्धयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दु भौम बुध वाक्पति काव्य शौरि स्वर्भानुकेतु दिविषत् परिषत् प्रधानाः त्वद्दासदा सचरमावजिदा सदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्ग निरपेक्ष निजान्तरङ्गाः कल्पागमाकलनया कुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्ग पदवीं परमां श्रयन्तः मध्या मनुष्य भुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायक दयादि गुणामृताब्धे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्त गरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभ पुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्स चिह्न शरणागत पारिजाता श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुट्पललोल दृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कवठकोल नृसिंहवर्णिन् स्वामिन् परस्वद तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूपा श्रीवेङ्कटाचलपते तव सुप्रभातम्। येला लवङ्ग घनसार सुगन्धितीर्थम् दिव्यम् वियत्सरति हेम घटेषु पूर्णम् धृत्वाद्य वैदिक शिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैः ककुभो विहङ्गाः श्रीवैष्णवाः सततमर्जितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कट सुप्रभातम्। ब्रह्मादयः सुरवराः समहर्षयस्ते सन्तः सनन्दन मुखास्वरयोगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मी निवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैक सेतो वेदान्त वेद्य निज वैभव भक्त भोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मी निवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैक सेतो वेदान्त वेद्य निज वैभव भक्त भोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभात समये स्मृतिरङ्गभागाम् प्रज्ञां परार्थ सुलभां परमां।